सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुर्प्रजाभ्यो भयं नः पशुभ्यः लंबोदरस्य विगतो विघ्ननाशो विनायकः धूम्रकेतुगणाध्यक्षो भालचन्द्रो विजानना द्वादशैतानिनामानीयपणे चतुर्यादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नस्तस्य न जायते शुक्लाम् भरतरम् देवम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नो शान्तये सिद्ध्यर्थम् पूजितो यः सुरासुरैः सर्वविघ्नः तस्मै गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये कर्मके गौरी नारायणी नमोऽस्तुते।